अथ षष्ठः सर्गः। तस्यां पुर्याम् अयोध्यायां वेदवित् सर्वसंग्रहः। दीर्घदर्शी महातेजः पौरजानपदप्रियः। इक्ष्वाकुणामतिरथो यज्वा धर्मपरो वशी। महर्षिकल्पो राजर्षिस्त्रिषु लोकेषु विश्रुतः। वलवान्निहतामित्रो मित्रवान् विजितेन्द्रियः। धनैश्च सञ्चयैश्चान्यैः शक्रवैश्रवणोपमः। यथा मनुर्महातेजा लोकस्य परिरक्षिता तथा दशरथो राजा लोकस्य परिरक्षिता। तेन सत्याभिसंघेन त्रिवर्गमनुतिष्ठता। पालिता सा पुरी श्रेष्ठा इन्द्रेणे वामरावती। तस्मिन् पुरवरे दृष्टा धर्मात्मानो बहुश्रुतः। नरास्तुष्टा धनै स्वै स्वै रलुब्धा सत्यवादिनः। नाल्पसंनिचयः कश्चि दासी तस्मिन् पुरोत्तमे। कुटुम्बीयो ह्य सिद्धार्थो गवा स्वधनधान्यवान्। कामी वा न कदोर्यो वा नृशंसः पुरुषः क्वचित्। द्रष्टुं शक्यो योद्धायां न विद्वान् न च नास्तिकः। सर्वे नराश्च नार्यश्च धर्मशीलः सुसंयता। मुदितः शीलवृत्त्याभ्यां महर्षय इवामलः। न कुण्डली न मुकुटी नास्त्रग्वी नाल्पभोगवान्। नामृष्टो न लिप्ताङ्गो न सुगन्धश्च विद्यते। नामृष्टभोजी न दाता नाप्यनङ्गदनास्कृधिक्। न हस्ताभरणो वापि दृश्यते नाप्यनात्मवान्। नानाहिताग्निर्नार्यज्ञा न क्षुद्रो वा न तस्करः। कश्चिद्दासी दयोध्यायां न चावृत्तो न शङ्कर। स्वकर्म निरता नित्यं ब्राह्मणा विजितेन्द्रियः। दानाध्यनयशीलाश्च संयताश्च प्रतिग्रहे। नास्तिको न नृती वापि कश्चिद् प्रहुश्रुतः। न सूयको न चासक्तो न विद्वान् विद्यते क्वचित्। न षडङ्गवादित्रास्ति न व्रतो न सहस्रदः। न दीनः क्षिप्तचित्तो व्या व्यथितो वापि कश्चन। कश्चिन्नरो वा नारी वा न श्रीमान् नाप्यरूपवान्। द्रष्टुं शक्यमयोध्यायां नापि राजान्यभक्तिमान्। वर्णे स्वग्रय चतुर्थेषु देवतातिथिपूजकः। कृतज्ञाश्च वदान्याश्च शूरा विक्रमसंयुतः। दीर्घायुषो नरः सर्वे धर्मं सत्यं च संसृतः। सहितः पौत्रपौत्रैश्च नित्यं स्त्रिभिः पुरोत्तमे। छत्रं ब्रह्ममुखं चासीत् वैश्यः छत्रमनुव्रतः। शूद्रः स्वकर्मनिरतास्त्रिन्वर्णानुपचारिणः। सातेनक्ष्वाकुणाथेन पुरी सुपरिरक्षिता। यथा पुरस्तान् मनुना मानं वेन्द्रेण धीमता। योधानामग्निकल्पानां पेशलानामर्षिणां सम्पूर्णाकृतविद्यानां गुहाकेसरणामिव। काम्बोजविषये जातेर्वाल्मीकैश्च हयोत्तमैः। वनायुजैर्नदीजैश्च पूर्णा हरिहयोत्तमैः। विन्ध्यपर्वतजैर्मत्तेः पूर्णा हैमवतैरपि। मन्दान्वितैरतिवलैर्मातङ्गैः पर्वतोपमेः। ऐरावतकुलीर्णैश्च महापद्माकुलैस्तथा। अञ्जनादापि निष्क्रान्तैर्वामनादपि च द्विपेः। भद्रैर्मन्द्रैर्मृगैश्चैव भद्रमन्द्रमृगैस्तथा। भद्रमन्द्रैर्भद्रमृगैर्मृगमन्द्रैश्च सा पुरी। नित्यमत्तेः सदा पूर्णा नागैरचलसंसिनेभिः। सायोजने द्विज भूयः सत्यनामा प्रकाशते। यस्यां दशरथो राजा वसं जगदपालयत्। तां पुरीं स महातेजा राजा दशरथो महान्। सशाश समित्रामित्रो नक्षत्राणीव चन्द्रमः। त्वां सत्यनामां दृढतोरनार्गलां गृहैर्विचित्रैरिपशोभितां शिवां। पुरीमयोध्यां निसहस्रसङ्कुलां शशास वै सक्रसमो महीपते। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे षष्ठः सर्गः।